वयं मनुष्याः जनाः भवन्ति। वयं मनुष्याः जनाः जनशक्तेः प्रतिनिधयः। राष्ट्रे शक्तिः द्विधा विभज्यते। राजशक्तिः प्रजाशक्तिः इति द्विधा। राजशक्तेः प्रजाशक्तिः बलीयसी इति महाभारते शान्तिपर्वणि भीष्मः युधिष्ठिरं संबोध्य उक्तवान्। कः उक्तवान्? भीष्मः। कम् उक्तवान्? युधिष्ठिरम्। संस्कृतेनैव उच्यते, सरलसंस्कृतमिदम्। उक्तवान् इत्युक्तौ वदति, मुखम् उद्घाट्य वदति। कः वदति? भीष्मः वदति। तेन उक्तं कः शृणोति? पाण्डवैः सहितः, अर्थात् चतुर्भिः पाण्डवैः सहितः कृष्णेन सहितः युधिष्ठिरः। महाभारते पर्वाणि भवन्ति, चाप्टर्स्। चाप्टर्स् इत्यस्य पर्वाणि। युद्धपर्वानन्तरं स्त्रीपर्व, अनुशासनपर्व, शान्तिपर्व एवं पर्वाणि भवन्ति। तत्र जनशक्तिविषये भीष्मः वदति। जनशक्तिः अर्थात जनसमूहस्य शक्तिः राजशक्तेः अपि बलीयसी इति भीष्मसन्देशः। भीष्मसन्देशः कं प्रति? पाण्डवान् प्रति। कृष्णमपि योजयित्वा वदति भीष्मः। प्रजाशक्तेः महत्त्वम् अहमेव न ज्ञातवान्। I didn't know power of प्रजा, people's power. अहं सर्वदा प्रभुशक्तिं पश्यामि स्म। प्रभुशक्तिर्नाम राजा, तस्य पुत्रः पुनः राजकुमारः। एवं राजशासने वंशावळि क्रमेण वंशपरम्परानुसारेण पट्टाभिषिक्तः राजा भवति। सः राजा वदति, अहम् अदण्ड्यः, सर्वशक्तिमान् अहं राजा। तदानीम् आगत्य राजपुरोहितः हैमर् अर्थात् दण्डं, धर्मदण्डं स्वीकृत्य तस्य उपरि त्रिवारं ताडयति। भवान् सर्वस्वं न, भवतः उपरि धर्मदण्डः अस्ति इति पट्टाभिषेकानन्तरं राजपुरोहितः राजस्य शिरसि त्रिवारं धर्मदण्ड्योऽसि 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 इति स्मारयति। धर्मः एव दण्डः। अतः दण्डसंहिता इत्यपि अनदर नेम फॉर आवर कॉन्स्टिट्यूशन।
यदा एकं राष्ट्रं भवति, राष्ट्रगीतं भवति, राष्ट्रगानं भवति, राष्ट्रध्वजः भवति, राष्ट्रपुष्पं भवति, राष्ट्रपक्षी भवति, इत्थं राष्ट्रस्य परम्परायाः द्योतकम् इदं सर्वं भवति। तथा अस्माकं स्वतन्त्रभारत उदयानन्तरं राष्ट्रगीतं निर्मितं। रवीन्द्रनाथ टैगोर जन गण मन अधिनायक जय हे भारत भाग्य विधाता, पंजाब सिंधु गुजरात मराठा द्राविड़ उत्कल वंद। एवं वयं द फर्स्ट स्टैंजा प्रथम पल्लवीं स्वीकृत्य वयं राष्ट्रगीतम् इति संविधाने एव लिखित्वा राष्ट्रगीतस्य उद्घोषणं कृतवन्तः। तदानीन्तनाः राष्ट्रपितरः संविधाननिर्मातारः। अतः वयम् अत्रापि सभायां श्रुतिमन्दिरे प्रतिदिनं गायामः। किन्तु एकं गीतम् इत्युक्तौ तत्र सेण्ट्रल् थीम् भवति, मास्टर् की वर्ड् भवति, प्रधानसूत्रं भवति। अत्र किं सूत्रं? सूत्रं पञ्च स्ट्याञ्जा मध्ये अस्ति। वयं केवलं प्रथम स्ट्याञ्जा जानीमः। पतन अभ्युदय बंधुर पंथा युग युग धावित यात्री, तुमि चिरसारथि तव रथ चक्रे मुखरित पथ दिन रात्रि। दारुण विप्लव माझे तव शंखध्वनि भाजे, संकट दुख त्राता जय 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 हे जय राजेश्वर भारत भाग्य विधाता, जय हे जय हे जय हे। एतद् वयं न गायामः, किन्तु अस्मिन् पद्ये पञ्च स्टैञ्जा अस्ति। एकं द्वितीयं स्टैञ्जा अपि मया इदानीं पद्यं श्रावितम्। अत्र ज्ञायते भारत भाग्य विधाता कः? भारत भाग्य विधाता कः? तत्र तुमि चिरसारथि तव रथ चक्रे पथ दिन रात्रि। तत्र यथार्थतया समग्र राष्ट्रगानस्य मूलमन्त्रः निहितः। अत्र अधिनायकः भारतस्य किं राष्ट्रपतिर्वा प्रधानमन्त्री वा? नहि, तत्र स्पष्टरूपेण रवीन्द्रनाथ टागोर महोदयेन सूचितं ध्वनितं, जय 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 हे जय राजेश्वर भारत भाग्य विधाता कः इत्युक्तौ युग युग धावित यात्री, तुमि चिरसारथि तव रथ चक्रे मुखरित पथ दिन रात्रि। अर्थात चिरसारथि इति पदमस्ति। चिरसारथि कः भवति? चिरसारथि भवति स्वयं श्रीकृष्णः। बहवः सारथयः भवन्ति, किन्तु चिरसारथिः कः? स्वयं श्रीकृष्णः। अतः समग्रगीतं गीतनिर्माणकाले कवेः मनोमण्डले विराजमानस्वरूपं साक्षात् पार्थसारथेः एव चित्रं तत्र। अतः वयं यद् गायामः अत्र, अधिनायको नाम साक्षात् परमात्मा इति ध्यानपूर्वकम् अस्माभिः जनगणमन राष्ट्रगीतं गेयम्। अग्रे भारतस्य जियोग्राफिकल
भौगोलिकं स्वरूपं निर्मितं वर्णितं, किन्तु बहवः भागाः अखण्डभारततः दूरं निष्कासिताः। खण्डितस्वरूपम् इदानीम् अस्माकं चक्षुषः पुरस्तात् विद्यते। एतत् खण्डितं रूपं भारतस्य अहं न सोढुम् इच्छामि, इदं भारतं न भवति इति तस्मिन्नेव दिने महर्षि अरविन्दः उक्तवान्, अखण्डभारतं यदा भवति तदानीमेव वयं स्वतन्त्राः। भारतभाग्यविधातुः श्रीकृष्णस्य परमात्मनः पुरस्तात् अस्माकं निवेदनम् इदमेव। पंजाब, सिंधु, गुजरात, मराठा, द्राविड, उत्कल, वंगा, छिन्नं भिन्नं खण्डितं स्वरूपम् इतोपि पुनः खण्डनं करणीयं, खण्डितं करणीयमिति केचन ते लिबरल इत्यादि नामना वामपन्थीय विचारधारया यदा यदा एतादृशं यथा यूरोप् वर्तते एकैक जिल्ला प्रदेशः एकं राष्ट्रम्, अतः पुनः खण्डितं कुर्मः इत्यपि षड्यन्त्रं चलति अन्तः तन्त्रं। तत्र वयं जागृताः जागृतप्रजा इटर्नल् विजिलेन्स् अस्माकं भवेत्। अतः भारतस्य भौगोलिकं स्वरूपं स्मरन्तः, केवलं भौगोलिकं स्वरूपम् अत्र दक्षिणभारते द्राविड, कर्नाटक इत्यादि भागाः, उत्तरे सिन्धु, गुजरात, मराठा, केवलं मृत्पिण्डरूपेण भारतं नास्ति, तद् भारतं परमात्मनः एव प्रतिमारूपेण अस्माकं चक्षुषः पुरस्तात् अस्ति। तथा भावयन्तः मनसि तां भावनाम् आवाहयन्तः वयं राष्ट्रगीतं प्रतिदिनं पठामः। ओम स्वस्ति।